अथ विनियोगः। हरिः ॐ मा मनो ज्योतिर्योगतामाद्यस्य बृहस्पतिर्यज्ञमिमन्दनो त्वरिष्टन् यज्ञगो समिमन्दधातु विश्वे देवास इह मादयन्तामो प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समेधा जनानां प्रतिधेनोमिवायति मुखासम्मा जह्वा इव प्रभयामुज्जिहानाः प्रभानवः शिश्रते नाकमच्छ। ॐ शीर्षे स्वाहा। ॐ मूर्धानन्देवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविज्ञो सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। ॐ शिखायै वषट्। हरिः ॐ मा मर्माणि ते ब्रह्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उदोर्परीयो वरुणस्ते कृणोतो जयन्तन्त्वानुदेवामरन्तु। ॐ कवचाय हुम्। ॐ विश्वतश्चक्षुरोत विश्वतो मुखो विश्वतो बाहुरोत विश्वतस्पात् सम्बाहुभ्यां धमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ यत्रत्रयाय वषट्। ॐ मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो रुद्रभामिनो बधीरे हविखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। अथ ध्यानम्। ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासेनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पंचवक्त्रं त्रिनेत्रम्। ॐ श्रीगणेशाय नमः। अथ रुद्राष्टाध्यायी। श्रीगणेशाय नमः। हरिः ॐ मा गणानां त्वा गणपतिगो हवामहे प्रियाणां त्वा प्रियपतिगो हवामहे निधीनां त्वा निधिपतिगो हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुप् अनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुभशोचेभिः शम्यन्तु त्वा द्विपदाजाश्च दुःखपदा स्त्रीपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः शोचेभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमाणेखयः सप्तदैव्याः पूर्वे खां पन्थामनुदृश्य धीरा अन्वालेभिरेरथियो नरस्मिन् रज्जाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योति खाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसोमनीखिनो जतन्ये कृण्वन्ति विदधे खुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जतपत्न्यानमुत चेतो धेतिश्चाज्योतिरन्तरमृतं प्रजासु यस्मान्नरेते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यद्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजो गुंहि यस्मिन् प्रतिष्ठिता रथनाभाविवार
संसाराः तस्मिंश्चित्तगो सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मानुख्यान्ये नीयते भीषुभिर्वाजिन इव हितप्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ मा सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात्त स भूमिगो सर्वतस्मृतवात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगो सर्पञ्जरभूतं च भाव्यं उतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमातोऽज्यायांश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयित् पुरुषः पादोऽस्येह भवत् पुनः ततो विश्वं व्यक्रामत्साशनानशने अभीततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहुतः सम्भृतं बृहदाद्यं पशूंश्चाशक्रे वायव्यानारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्वहुतारेचः सामानि जज्ञिरे छन्दागुंषि जज्ञिरे तस्माद्यस्मादजायत तस्माद्दश्वा अजायन्त जे केचोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः तं यज्ञं बरेः किपरोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारेखयश्च जे जत्पुरुखं यदधुः गतिधाभ्यकल्पयन्नामुखं किमस्यासीत् किं बाहु किमूरुपाद उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागो शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुष प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगो शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोका अकल्पयन् चतुर्मुखेन हविखा देवा जज्ञमतन्पत वसन्तोऽस्यासीदाद्यन् ग्रीक्म इत्मः शरद्धविः सप्तास्यासन् परिधय स्त्रीः सप्त समिधः कृताः देवा जद्यज्ञन्तन्वाना अभतनन् पुरुखं वशुम्ब जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाभिदधूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वा ते मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्रह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्वैवं ब्रह्मणो विद्यात् तस्य देवा असन्वशे श्रीशते लक्ष्मीश पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपविष्णो व्यातं इष्णन्निखाणामुम् इखाण सर्वलोकं मयिखाण हरिः ॐ मा आशुः शिशानो बृखभो न भीमो घना घनः क्षोभणश्च रेखणीनां क्रन्दनो निमिख एकवीरः शतगोसेना अजयत्साकमिन्द्रः सन्क्रन्दनेना निमिखेन जिष्णुना जुतकारे
विश्वानेन दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सध्वञ्जुधो नर इखुहस्तेन वृषणा स इखुहस्तैः स निखङ्गिभिर्वशे स गोसृष्टा स युध इन्द्रो गणेन स गोसृष्टजित् सोमपाबाहुषर्ध्युग्रधन्वा पतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहा मित्रा अपबाधमानः प्रभञ्जन्तु सेनाः प्रमृणो जुधा जयन्नस्माकमेध्यवितारथानां बलाविद्न्यायस्तविरः प्रवीरः सहस्वान्वादी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजैत्रमिन्द्ररथमातिष्ठ गोवित्त गोत्रभिदङ्गोविदं वज्रबाहुञ्जयन्तमज्म प्रमृणन्तमोजसा इमगो सजाता अनुवीरयध्वमिन्द्र गोसखायो अनुसगोरभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रेतनाखाडयुध्योऽस्माकगोसेना अवतु प्रयुत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जति नाञ्जयन्तीनां वरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गोषर्ध उग्रह्म महामनसां भुवनच्यवानां घो घो देवानां जयतामुदस्तात् उद्धरे खयमघवन्नायुधान्युत्सत्वनां मामकानां मनागुंसे उद्वृत्रहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समरेते खुद्वजे ख्वस्माकञ्जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु उदेव अवताहवेखु अमेघाञ्चित्तं प्रतिलोभयन्ति गृहाणागान्यपुए परेः अभिप्रेहिर्निर्यः हित्सुशोकैरन्धेना मित्रास्तमसा सचन्ताम् अवसृष्टा परापतशरव्ये ब्रह्म स घोषिते गच्छा मित्रान् प्रपद्य स्वमामेघान् कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म गच्छतु उग्रावः सन्तु बाहवो नाधृख्या यथा सथ असौ जासेना मरुतः परेखामभ्यैति न ओजसा स्पर्धमाना ताङ्गो हततमसा पव्रतेन जथा मे अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाः शर्म गच्छतु मर्माणि ते बर्मणाच्छादयामि सोमस्वाराजामृतेनानुवस्ताम् उरोर्बरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ॐ बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधद्न्यपता बबिहरुतं वातजोतोजो अभिरक्षतित्मना प्रजाः पुपोख पुरुधा विराजति उदुत्यञ्जात वेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेना पावकचक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि दैव्यावद्वर्धु आगतगोरथेन सूर्यत्वचा मध्वा जज्ञगोसमञ्जाथे तं प्रत्नथायं वेनश्चितरं देवानां तं प्रत्नथा पूर्वथा विश्वथे मथा ज्येष्ठतातिम्बरे हि खदगुस्वर्विदं प्रतीचीनं व्रजनन्दो हसेधुनिमाशुञ्जयन्तमनुयासु वर्धसे अयं वेनश्चोदयत्प्रश्निगर्भा ज्योतिर्जरायुरजसोऽभिमाने इममपागो सङ्गमे सूर्यस्य शिशुन्न विपरामतिभिरिहन्ति चित्रं देवानामुदगादनेकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदधे सुषष्टि विश्वानरः सविता देव एतु अपि जथा जुवानो मत्सधानो विश्वं जगदभिपित्वे मनीखा जदद्य गच्छ वृत्रहन्नुदगा अभिसूर्य सर्वं
तदिन्द्रते वशे तरणिर्विश्वदरे शतज्योतिकृतसि सूर्य विश्वमाभासिरोचनं सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विदतगो सञ्झभार जदेदयुक्तहरितः सधस्थादाद्रात्रिवासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्योरूपं रेणुते द्योरूपस्थे अनन्तमन्यदृशदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति वर्मः असि सूर्यबडादित्यमः असि महस्ते सतो महिमापनस्यते धा देवमः असि वत्सूर्यश्रवसामः असि सत्रा देवमः असि मह्नादेवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जजमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरग्नो हसः पिप्रेता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेना देवो जाति भुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामे खुङ्गिरिशन्तहस्तेभिर्भृक्षस्तवे शिवाङ्गिरित्रताङ्गुरु माहि गोंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छाब्बदामसि यथा नः सर्वमि जगद यक्ष्मगो सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक आहिश्च सर्वाञ्जं भयन् सर्वाश्च जातु धान्योधराचिः परासुवा असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जय जैनगो रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखागो हेड इमहे असौ जो वसर्पति नीलग्रीवो विलोहितः ओतैनङ्गोपा अत्रेषन्नोदहार्जः सत्रेष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः प्रामुञ्च धन्वनस्त्वमुभयोरार्ज्ञोर्ज्यं जाश्चते हस्त इखवः पराता भगवो बब विजयन् धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् प्रेणक्तो विश्वतः अथो ज इखोधिष्ठवारे अस्मन्निधेहितम् अवतत्यधनुष्वग्गो सहस्राक्षशते खुधे निषीर्ज शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तो केतनये मान आयुखि मानो गोघुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो बधीरे हविखमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शकपिञ्जराय त्विकीमते पथीनां पतये
नमो नमो हरिकेशाय पवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिभस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषा याक्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वानां पतये नमो नमः सहमानाय दिव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रेकायिभ्यो जिघागुंसद्भ्यो मुषणतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो व्यक्रेन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायुभ्यश्च वो नमो नम आतन्वा नेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्योऽस्यद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमोऽश्वेभ्यो स्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रिगोहातीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गित्सेभ्यो गित्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रेभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कन्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगायुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः श्रुपाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय च घुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्हियसे च नमो वृद्धाय च शब्दे च नमो ग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्र्याय च शेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो
जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसृजाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः शवाय च प्रतिशवाय च नमः आशुखेनाय चाशुरथाय च नमः शूराय चावभेदिने च नमो विल्मिने च कवचिने च नमो बर्मिणे च बरूधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमरेशाय च नमो निखङ्गिने चेखुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वेद्र्याय च तप्याय च नमो मेघ्याय च द्वितीयाय च नमो बर्ख्याय च बर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च बार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्त्याय च फेन्याय च नमः श्रीकक्याय च प्रवाजाय च नमः किगंशीलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः ईरिण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गिह्जाय च नमो हृदजाय च निवेक्त्याय च नमः काट्याय च घ्वरेष्ठाय च नमः शुक्त्याय च हरित्याय च नमः पागोसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वः किरीकेभ्यो देवा नागुणहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षीणत्केभ्यो नमः आनिरेहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेघां पशूनामाभिर्मारोग्मोचनः किञ्चनाममत्ता इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरा हेमतिः यथा समासद्विपदे च दुःपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनोः शिवा विश्वाः भेखजी शिवा रुदस्य भेखजीतयानो मृडजीवसे परिणो रुद्रस्य हेतृव्रेणक्तुपारित्वे खस्य दुर्मतिरघायोः अवस्थिरामगवध्यस्तानुक्वमेध्वस्तोकायतनयाय मृडा मेढुष्टम शिवतम शिवो नः सोमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदाघहि
विक्रीर्द्रव्यलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगो हेतयोऽन्यस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् तेखागो सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवा अधि तेखागो सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवग्गो रुद्रा उपश्रिताः तेखागो सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः तेखागो सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे कुसखबिञ्जराय नीलग्रीवाभिलोहिताः तेखागो सहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयोऽभिषिखासः कपर्दिनः तेखागो सहस्रयोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृदा आयुर्युधः तेखागो सहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रेकाहस्तानि खङ्गिणः तेखागो सहस्रयोजने वधन्वानि तन्मसि जेन्ये खुवि विध्यन्ति पात्रे खुपिबतो जनान्न तेखागो सहस्रयोजने वधन्वानि तन्मसि ज एतावन्तश्च भूयागुषश्च दिशो रुद्राब्दितस्थिरे तेखागो सहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जेखाम्बरे खमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्विग्मोजस्य नो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेखाम्पात इकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्विग्मोजस्य नो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नामिघवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्विग्मोजस्य नो द्वेष्टितमेखाञ्जम्भे दद्मः हरिः ॐ अभयगो सोमव्रते तव मनस्तनूखो बिभ्रतः प्रजावन्तः सचेमहि एखते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैखते रुद्रभाग आखुस्ते पशुः अवरुद्रमदीमहजवदेवं त्र्यम्बकं यथा नो वक्ष्यसस्करद्यथा नः श्रेयसस्करद्यथा नो व्यवसाययात् भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रा वसन्तेन परो मोजवतोतिः अवतत धन्वा पिनाकावसः कृत्तिवासा अहिगो सन्नः शिवोतिः त्रयायुखं
जामादग्नेः कश्यपस्य त्र्यायुखं यद्देवे खुत्र्यायुखं तन्नो अस्तु त्र्यायुखं शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहिगोंसेः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजा स्वाय सुवीर्जाय हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासह्वाश्चाभियुग्वा च विक्षिपः स्वाहा अग्निगो हृदयेनाशनिगो हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जक्ना सर्वं मतस्नाभ्यामेशान्नं मन्योना महादेवमन्तः पारेशव्येनोग्रन्देवन् वनिष्ठुना वसिष्ठः नोः शिङ्गे निकोश्याभ्याम् उग्रं लोहितेन मित्रगो सौभृत्येन रुद्रं दौर्भृत्येनेन्द्रं प्रक्रीडेन मारुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगो रुद्रस्यान्तः पार्श्व्यं महादेवस्य जकृच्छर्वस्य वनिष्ठोः पाशुपतेः पुरी तत्त लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा व्यासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निखकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहाद्या वा पृथिवीभ्यागु स्वाहा हरिः ॐ बाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यत्नेन कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तं च म आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यत्नेन कल्पन्तां ओजश्च मे सोहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे सीनि च मे पादुगुघि च मे शरीराणि च म आयुश्च मे जरा च मे यत्नेन कल्पन्तां ज्यैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे बरेखिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे यत्नेन कल्पन्तां सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनक्ष्यमाणं च मे सूक्तं च मे सुकृतं च मे यत्नेन कल्पन्तां प्रेतं च मे प्रेतं च मे यक्ष्मं च मे नामाय च मे जीवातुश्च मे दीर्घायुत्वं च मे नामितरं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे यत्नेन कल्पन्तां जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च
मे सूष्य मे प्रसूष्य मे सीरञ्च मे लयश्च मे जतनेन कल्पन्तां शञ्च मे मयश्च मे प्रियञ्च मे नो कामश्च मे मे सौमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे बसीयश्च मे दशश्च मे जतनेन कल्पन्तां ऊर्क्ष मे सूनरेता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे शक्तिश्च मे सपीतिश्च मे ग्रेखिश्च मे दृष्टिश्च मे जैतञ्च म औद्भिद्यञ्च मे यद्येन कल्पन्तां रायश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे क्षितञ्च मे नञ्च मे शुच्च मे जतनेन कल्पन्तां वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भाविक्ष्यश्च मे सुगञ्च मे सुपथ्यञ्च म रिद्धञ्च म रिद्धिश्च मे क्लेप्तञ्च मे क्लेप्तिश्च मे मतिश्च मे सुमतिश्च मे जतनेन कल्पन्तां प्रेहयश्च मे जवाश्च मे माघाश्च मे तिलाश्च मे मुद्गाश्च मे हल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामा काश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जतनेन कल्पन्तां अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे त्रपुच मे जतनेन कल्पन्तां अग्निश्च म आपश्च मे विरुधश्च म ओखधयश्च मे कृष्टपचयाश्च मे कृष्टपचयाश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जतनेन कल्पन्तां वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिया च मे गतिश्च मे जतनेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जतनेन कल्पन्तां मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जतनेन कल्पन्तां पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जतनेन कल्पन्तां अगोंशश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपागुंशुश्च मे अन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च मे जतनेन कल्पन्तां आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मौरुत्वदीयाश्च मे निखकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाक्नीवतश्च मे हारियोजनश्च मे जतनेन कल्पन्तां शुचश्च मे चमसाश्च मे वायुव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिखवने च मे पूतभृच्च म आधवनीयश्च मे वेदिश्च मे बरेहिश्च मे बभ्रेथश्च मे स्वगाकारश्च मे जतनेन कल्पन्तां अग्निश्च मे घर्मश्च मे अर्कश्च मे शोर्चश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे धितिश्च मे दितिश्च मे यौश्च मे कुलयः शक्वरयोदिशश्च मे जतनेन कल्पन्तां व्रतञ्च म ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे उर्वष्ठीवे बृहद्रथन्तरे च मे जतनेन कल्पन्तां एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे
नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश म एकविंशतिश मे त्रयोविंशतिश मे त्रयोविंशतिश मे पञ्चविंशतिश मे पञ्चविंशतिश मे सप्तविंशतिश मे सप्तविंशतिश मे नवविंशतिश मे नवविंशतिश म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जतन्येन कल्पन्तां मा चतुरश्च मे ष्टौ च मे द्वादश च मे द्वादश च मे षोडशश्च मे षोडश मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे खट्त्रिंशच्च मे खट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जतन्येन कल्पन्तां त्रयविश्च मे त्रयविश्च मे द्वितीयवार्च मे द्वितीयौहि च मे पञ्चाविश्च मे पञ्चाविश्च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवार्च मे तुर्जौहि च मे जतन्येन कल्पन्तां पष्ठवार्च मे पष्ठौहि च म उक्षा च मे वसा च म निखभश्च मे बेहच्च मे नड्वाश्च मे धेनुश्च मे जतन्येन कल्पन्तां वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा घृतवे स्वाहा बसवे स्वाहा हर्पतये स्वाहाग्ने मुग्धाय स्वाहा मुग्धाय वैनगोषिणाय स्वाहा विनगोषिण आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्तेरान्मित्राय जन्तासि जमन ऊर्जेत्वा वृष्ट्यैत्वा प्रजानां त्वाधिपतयाय आयुर्जतनेन कल्पतान् प्राणो जतनेन कल्पतान् चक्षुर्जतनेन कल्पता गोश्रोत्रं जतनेन कल्पतान् वाक्जतनेन कल्पतां मनो जतनेन कल्पतामात्मा जतनेन कल्पतान् ब्रह्मा जतनेन कल्पतान् ज्योतिर्जतनेन कल्पता गोस्वर्जतनेन कल्पतान् प्रेष्ठं जतनेन कल्पतान् जतन्यो जतनेन कल्पतां स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा।